ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकं 6 श्लोक 2। जङ्घे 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 तलातलं तलातलं तलातलम् अथः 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 तलातलमथो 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 सुतलं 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 च जानु च जानु च जानु। जङ्घे तलातलमथो जङ्घे तलातलमथो जङ्घे तलातलमथो सुतलं च जानु सुतलं च जानु सुतलं च जानु। जङ्घे तलातलमथो सुतलं च जानु जङ्घे तलातलमथो सुतलं च जानु जङ्घे तलातलमथो सुतलं च जानु। किञ्च उरुभागयुगलं किञ्च उरुभागयुगलं किञ्च उरुभागयुगलं किञ्चोरुभागयुगलं किञ्चोरुभागयुगलं किञ्चोरुभागयुगलं। वितल अतले द्वे वितल अतले द्वे वितल अतले द्वे वितलातले द्वे वितलातले द्वे वितलातले द्वे। किञ्चोरुभागयुगलं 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 वितलातले द्वे वितलातले द्वे वितलातले द्वे। किञ्चोरुभागयुगलं वितलातले द्वे किञ्चोरुभागयुगलं वितलातले द्वे किञ्चोरुभागयुगलं वितलातले द्वे। जङ्घे तलातलमथो सुतलं च जानु जङ्घे तलातलमथो सुतलं च जानु जङ्घे तलातलमथो सुतलं च जानु। किञ्चोरुभागयुगलं वितलातले द्वे किञ्चोरुभागयुगलं वितलातले द्वे किञ्चोरुभागयुगलं वितलातले द्वे। जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलं वितलातले द्वे जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलं वितलातले द्वे जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलं वितलातले द्वे। क्षोणीतलं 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 जघनं जघनं जघनम् अम्बरम् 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 अङ्ग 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 जघनमम्बरमङ्ग जघनमम्बरमङ्ग जघनमम्बरमङ्ग। क्षोणीतलं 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 जघनमम्बरमङ्ग जघनमम्बरमङ्ग जघनमम्बरमङ्ग। नाभिः नाभिः नाभिः। क्षोणीतलं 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 जघनमम्बरमङ्ग नाभिः जघनमम्बरमङ्ग नाभिः जघनमम्बरमङ्ग नाभिः। क्षोणीतलं जघनमम्बरमङ्ग नाभिः क्षोणीतलं जघनमम्बरमङ्ग नाभिः क्षोणीतलं जघनमम्बरमङ्ग नाभिः। वक्षः च वक्षः च वक्षः च वक्षश्च वक्षश्च वक्षश्च। शक्रनिलयः तव शक्रनिलयः तव शक्रनिलयः तव शक्रनिलयस्तव शक्रनिलयस्तव शक्रनिलयस्तव। चक्रपाणि चक्रपाणि चक्रपाणि। वक्षश्च वक्षश्च वक्षश्च। शक्रनिलयस्तव शक्रनिलयस्तव शक्रनिलयस्तव। चक्रपाणि चक्रपाणि चक्रपाणि।
वक्षश्च शक्रनिलयस्तव चक्रपाणे वक्षश्च शक्रनिलयस्तव चक्रपाणे वक्षश्च शक्रनिलयस्तव चक्रपाणे क्षोणीतलं जघनमम्बरमङ्गनाभिः क्षोणीतलं जघनमम्बरमङ्गनाभिः क्षोणीतलं जघनमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे वक्षस्तव शक्रनिलयस्तव चक्रपाणे वक्षश्च शक्रनिलयस्तव चक्रपाणे जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलं वितलातले द्वे जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलं वितलातले द्वे जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलं वितलातले द्वे क्षोणीतलं जगनमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे क्षोणीतलं जघनमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे क्षोणीतलं जघनमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलं वितलातले द्वे क्षोणीतलं जघनमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलं वितलातले द्वे क्षोणीतलं जघनमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलं वितलातले द्वे क्षोणीतलं जघनमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलं वितलातले द्वे क्षोणीतलं जघनमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलं वितलातलं द्वे क्षोणीतलं जघनमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलं वितलातले द्वे क्षोणीतलं जघनमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे।